श्रीमद्वाल्मीकिरामायणं बालकाण्डं षट्पञ्चाशः सर्गः वसिष्ठब्रह्मदण्डेन विश्वामित्रास्त्रे निर्गी निगीर्णे सति शत्रबलं निग्र निगर्ह्य विश्वामित्रेण ब्रह्मण्याधिगमाय तपश्चरणस्य एवमुक्तो एवमुक्तोऽवसिष्ठेन विश्वामित्रो महाबलः आग्नेयमस्त्रम मुद्दिश्य तिष्ठतिष्ठेति चाब्रवीत ब्रह्मदण्डं समुद्यम्य कालदण्डमिपि वापरं वसिष्ठो भगवान् क्रोधातिदं वचनमब्रवीत शत्रवद्धो स्थितो स्थितो स्मेश यद्बलं तद्धि नाशयाम यद्यते दर्पम शस्त्रस्य तव गाधिज क्वच्छते क्षत्रिय बलं क्वच ब्रह्म बलमह पश्य ब्रह्म बलम दिव्यम मम क्षत्रियपांसन तस्यास्त्रं गाति पु, पुत्रस्य घोरमाग्नेयमुत्तमं ब्रह्मदण्डेन तच्छान्तम् अग्नेर् वेघैवाम्भसा वारुणं चैव रौद्रं च ऐन्द्रं पाशुपतं तथा ऐशिकं चापि चिक्षेप कुपितो घाधिनन्दनः मानवं मोहनं चैव गान्धर्वं स्वापनं तथा जृम्भनं मोहनं चैव सन्तापन विलापने शोषणं धारणं चैव वज्रमस्त्रं सुदुर्जयं ब्रह्मपाशं कालपाशं वारुणं पाशमेव च यितं शुष्कार्ध्रे अशनी तथा दण्डास्त्रमत पैशाचं क्रौञ्जमस्त्रं तथैव च धर्मचक्रं कालचक्रं विष्णुचक्रं तथैव च वायव्यं मतनं चैव अस्त्रं भयशिरस्तथा शक्तिद्वयं च शिक्षेप कङ्कालं मुसलन्तता वैद्याधरम् महास्त्रं च दारुणं त्रिशूलमस्त्रं घोरं च कापालमतकङ्कनम् एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन वसिष्ठे जपतां श्रेष्ठे तद् तदद्भुतमिवा भव तानि सर्वाणि दण्डेन ग्रसते ब्रह्मण सुत तेषु शातेषु ब्रह्मास्त्र क्षिप्तवाग्नंदन तदस्त्र मुद्यत दृष्ट् देवासापुरग देवा संभ्रांता गंधर्वा स महोरगाक्यसी सन्स्त ब्रह्मास्त्रे समुधीरिते तद, तदप्यस्त्रं महाघोरं ब्राह्मं ब्राह्मेण तेजसा वसिष्ठो ग्रसते सर्वं ब्रह्मदण्डेन राघव ब्रह्मास्त्रं ग्रसमानस्य वसिष्ठस्य महात्मनः त्रैलोक्यमोहनं रौद्रं रूपमासीत् सुदारुणम् रोमकूपेशु सर्वेशु वसिष्ठस्य महात्मनः मरीचैव तेष्पे निष्पेतु रग्नि प्राज्वल ब्रह्म दंडश्च वसिष्ठस्य करोध्यतः विधूमैव कालाग्निर्यमदण्डैवापरः ततोस्तुवन् मुनिगिष्ठ जपतांबरम अमोघं ते बलम ब्रह्मस्ते धारय तेजस निगृहत स्वया ब्रह्म विश्वाम बलम अमोघंते बल श्रेष्ठ लोका सन्त गत, गता मुक्त महातेज शम छक्रे महाबल विश्वाम विनीस्थेय दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे तदेतत् प्रसमीक्षाहम् प्रसन्नेन्द्रियमानसः तपो महत्समास्थास्ये यद्वयि ब्रह्मत्वकारणम् शे श्रीमद् रामायणे वालमीक आदि कालकांडे षटाश सर्गः